खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरां शङ्खं संदधतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिभाष्यपाददशकां सेवे महाकालिकां यामस्तौत स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चंडिकाय। ओम ऐं मार्कण्डेय उवाच सावर्णी सूर्यतनयो यो मनुः कथ्यतीष्टमा निशामय तदुत्पत्तिं विस्तरार्गदतो मम महामायानुभावेन यथा मन्वन्तराधिप स बभूव महाभाग सावर्णिस्तनयो रवे स्वारुचिसोन्तरे पूर्वं चैत्रवंश समुद्भवं सुरथो नाम राजा बुध समस्ते क्षितिमण्डले तस्य पालयत सम्यक् प्रजापुत्र निवौरसान् बभूव शत्रवो भूपा कोलाभिध्वंसिनस्तदा तस्य तैरभवद्युद्ध मतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाभिध्वंसिविर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवद आक्रांत समहाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशोपलं चापरितं तत्रापि स्वपुरे ततः ततो मृगयाव्याजेन ऋतस्वाम्य स भूपति एकाकी हयमारुह्य जगाम गहनं वनं सतत्राक्षममद्राक्षिर द्विजवर्यस्य मेधसः प्रशान्त स्वपदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कंसित् सकालं च मुनिनातेन सत्कृतः इतश्चेतश्च विचरं तस्मिन् मुनिरमाश्रमे सोचिन्तयत् तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तद् मत्प्रीत्यैस्तैरसत्प्रीत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपदप्स्यते इममानुगता नित्यं प्रसादधनभोजने अनुप्रत्यं ध्रुवं तेत्य कुर्वन्त्यन्यमहीभृताम् असम्यक् व्यवशीलैस्तैः कुर्वद्भिः सततव्ययम् संचिता सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्य प्रश्रयावनतो नृपं वैश्योवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनैर्दारे पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरतश्चाप्तबन्धुभिः सोऽहं न वेत्ति पुत्राणां कुशलात्मिकां प्रवृत्तं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहक्षेमम् अक्षेमं किं नु साम्प्रतं कथं ते किं नु सदवृत्ता दुर्वृत्ता किं नु मे सुता राजोवाच यैर्निरस्तो भवान् लुब्धे पुत्रदारादिविर्धने तेषा किं भवतः स्नेहाम् अनुबध्नाति मानसम् वैश्योवाच एवमेतदिथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैषं त्यज्य पितृस्नेहं धनलुब्धिर्निराकृतः पतिस्वजनहार्दं च आर्धितेष्वेव मे मनः किमेतान्न विजानामि जानन्नपि महामते यत्प्रेम प्रमणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्ति स्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ तथा न्यायं यथाहं तेन संविदम् उपविष्टौ कथा काश्चिदचक्रुर्वैश्यव पार्थिवौ राजोवाच भगवं स्वामहं प्रष्टुम् इच्छामेकं वदस्फुरद दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राजाङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तम अयं च निकृतः पुत्रैर्दारैर्वृत्तैस्तथोञ्जितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यते एवमेष तथाहं च द्वावप्यत्यत्र दुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग
यन्मोहो ज्ञानिनोरपि ममास्य च भवत्तेषा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धा प्राणिनः केचित् रात्रावन्ना स्थापरे केचित् दिवा तथा रात्रौ पाणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं नु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभयो ज्ञानेऽपि सति पश्यतान् पतङ्गान् छावचुञ्चुषो कणमोक्षादितान् मोहात् पीड्यमानान् भिक्षुदां मानुषा मनुजव्याघ्रा साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यति तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रां जगत्पते महामाया हरिस्तैसा तया संमह्यते जगज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तथा विसृजते विश्वं जगते सचराचरं सैसा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर् हेतुभूता सनातनी संसारबन्ध हेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवान का ही सा देवी महामायेत्यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजः यत्प्रभावा च सा देवी यत्स्वरूपा यद्विभवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बरः हरिश्रुवाच नित्येव सा जगन्मूर्ते तस्या सर्वमिदं ततं तथापि तत्समुत्पत्तिर् बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थं माविर्भवति सा यदा उत्पन्ने तदा लोके सा नित्याप्यभिधीयते योगनिद्रां तथा विष्णुरं जगत्ते कारणविकृते आस्तिद्यशेषमपजत कल्पान्ते भगवान् प्रभु तथा द्वावशुरौ घोरौ विख्यातौ मधुकैटभौ विष्णु कर्णमलोद्भूतौ अन्तु ब्रह्माण्डमुद्यतौ सनाभिकमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां ताम् एकाग्रः हृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णुरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वसट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या ज्ञानोच्चार्य विशेषतः त्वमेव सन्ध्यां सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगद त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं सृष्टिरूपा च पालने तथा समृद्धिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रि सदारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा संख्यिनी चापिनी बाण भुषुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्ये व्यस्तति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् त्वदित वस्तु सदसत्वाखिलात्मिके तस्य सर्वस्य या शक्तिः स्वात्मं किं स्तूयते सदा यया त्वया जगत्स्रष्टा जगत्पात्यतीयो जगद सोऽपि निद्रावसं नीत्वा कस्तां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणम् अहमीशान एव च कारितास्ते यतो तस्तां कस्तोतु शक्तिमान् वेद सा त्वमित्थं प्रभावस्त्वेदुदाय देवी संस्तुतः मोहयैते दुराधरसा वसुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्चक्रियतामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं सुता तदा देवी तामसी तत्र वेदसा विष्णु प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रस्य नासिका बाहो हृदये व्यस्तदोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात्तः सदृशे च तौ मधुकैटभौ दूरात्मा नावती भीति पराक्रमो क्रोधरक्तेक्षणावत्तुं ब्राह्मणं जनितोद्यमो समुत्थाय ततस्तापि युते भगवान् हरे पञ्चवर्षसः
सहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तौ वरुस्मत्तो प्रीयतामिति केशवम् श्री भगवान् उवाच भवेतां मध्य मे दुष्टो मम मध्याहुवापि किमन्येन वरेणात्र एतावद्विवृतं मम श्रीवाच वञ्चिताभमिति तदा सर्वमापोमयं जगद विलोक्य काभ्यं गदितो भगवान् कमलेक्षणः आवं जहीन यत्पूर्वी सलिलेन परिप्लुता ऋषिरुवाच तथैरुक्ता भगवता शङ्खचक्र गदाभृता कृत्वा चक्रेण वै छिन्ने जगने शिरसि तयो एवमेषा समुत्पन्ना ब्राह्मणा संस्कृता स्वयं प्रभावमस्या देव्यास्तु भूय शृण्वदामि ते इति श्री मार्कण्डेय पुराणे सावर्णिक मन्वन्तरे देवी मातृ मधुवैतव नाम प्रथमोऽध्यायः।